श्रीमन्नारायणीयं एनबै एडवदशकं कुचेलोपाख्यानमु कुचेलनामा भवतस्य कीर्थतां गतः ससान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशिलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे बतवृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इति रितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदा तदा त्वदालोकनकौतुकाध्ययौ वहन् पटां ते पृथुकानुपायनं गतो यमाश्चर्यमयीं भवत्पुरीं गृहेषु भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथय पुरा कृतं यदिन्धनार्तं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादथा प्रगृह्यमुष्टौ सकृदाशिते त्वया कृतं कृतं नन्वियते ते सम्भ्रमात् रमा किलोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् बता परेद्युद्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाशिष्यमदास्यदच्छुतो वदामि भार्यां किमिति व्रजन्नसौ त्वधुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणितिप्रमालयम् किं <im> मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्शवल्लभां सखीपरीतां मणिहेमभूषितां बुबोधच तत्करुणां महाद्भुतं सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीशहरस्वमे गदान् कुचेलोपाख्यानमु अनु एनपदि एडवदशकं समाप्तम् नारायण नारायणगोविन्द श्रीमन्नारायण नारायणगोविन्द नारायण गो नारायण गोविन्द लक्ष्मीनारायण गोविन्द